श्री वृंदावन बिहारी लाल की जय। आइए हम सभी मिलकर के आज श्रीमद् भागवत जी के प्रथम स्कंद के षष्ठम अध्याय में प्रवेश करते हैं। सभी अपनी अपनी भागवत जी खोल लें और आज का पाठ प्रारंभ करते हैं। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। अथ षष्ठोऽध्यायः। सूत उवाच एवं निशम्य भगवान् देवर्षे जन्मकर्म च भूयः पप्रक्षतं ब्रह्मन् व्यासः सत्यवती श्रुतः। व्यास उवाच भिक्षुभिर्विप्रवशते विज्ञानादेष्ट्रिभिस्तव वर्तमानो वयस्याद्ये ततः किमकरोत् भवान् स्वायंभुवकयावृत्या वर्तितं ते परं वयः कथं चेदमुदस्राक्षिः काले प्राप्ते कलेवरं प्राक्कल्पविषयामेतां स्मृतिं ते सुरसत्तमा नैयेष व्यवधात् काल एष सर्वनिराकृतिः। नारद उवाच भिक्षुभिर्विप्रवशते विज्ञानादेष्ट्रिभिर्मम वर्तमानो वयस्याद्ये तत एतदेकारशम् एकात्मजा मे जननी योऽसिन्मूढा च किङ्करी मय्यात्मजेनन्यगतौ च कृष्णेहानुबन्धनम् सा स्वतन्त्रा न कल्पासीद् योगक्षेमं ममेक्षति ईशस्य हि वसे लोको योषा दारुमयी यथा अहं च तद्ब्रह्मकुले ऊशिवांस्तदपेक्षया दिग्देशकालाव्युत्पन्नो बालिकः पञ्चहायनः एकता निर्गतां गेहा दुहन्तीं निशिगां पथि सर्पोदशत्पदः स्पृष्टः कर्मणां कालनोदितः तदा तदहमीशस्य भक्तानां समवीक्ष्यतः अनुग्रहं मन्यमानः प्रातिष्ठं दिशमुत्तरान् स्फीताञ्जनपदांस्तत्र पुरग्रामवृजाकरान् कीटखर्वटवाटीश्च वनान्योपवनानि च चित्रधातुविचित्राद्रीन् इव भग्नाभुजद्रुमान् दलाशयांच वजलान् नलिनीः सुरसेविताः चित्रस्वनैः पत्ररथैर्बिभ्रमद्भ्रमरश्रियः नलवेणुसरस्तम्भ कुशकीचकगह्वरम् एक एवातियातोऽहमद्राक्षं विपिनं महत् घोरं प्रतिभयाकारं द्यालोलुकशिवाजिरं परिश्रान्तेन्द्रियात्माहं तृट्परीतो बुभुक्षितः परिश्रान्तेन्द्रियात्माहं तृट्परीतो बुभुक्षितः स्नात्वा पीत्वा हृदे नद्या उपस्पृष्टो गतश्रमः तस्मिन्निर्मनुजेरण्ये पिप्पलोपस्थः आत्मनात्मानमात्मस्थं यथा श्रुतमचिन्तयत् ध्यायतश्चरणाम्भोजं भावनिर्जितचेतसा उत्कण्ठाश्रुकराक्षस्य हृद्यासीन्मे शनिर्हरिः प्रेमादिभरनिर्भिन्न पुलिकाङ्गोतिनिर्वृतः आनन्दसम्प्लवे लीनो नापश्यमुभयं मुने रूपं भगवतो यत्तन्मनः कान्तं सुचापहम् अपश्यन् सहतोत्तस्थे विक्लव्या दुर्मना इव यद्रक्षुस्तदहं भूयः प्रणिधाय मनोहृदि वीक्ष्यमाणोऽपि नापश्यमवितृप्त इवातुरः एवं यतन्तं विजने मामाहागोचरो गिरां गम्भीरश्लक्ष्णया वाचा शुचः प्रशमयन्निव हन्तास्मिन् जन्मनि भवान् मां द्रष्टुमिहार्हति अविपक्वकषायाणां दुर्दर्शोऽहं कुयोगिनां
सकृत् यद्दर्शितं रूपम् एतत् कामायते नघ मत्कामः शनकैः साधु सर्वान् मुञ्चति ऋच्छयान् सत्सेवया दीर्घया ते जाता मयि दृढा मतिः हित्वा वद्यमिमं लोकं गन्तामज्जनतामशि मतिर्मयि निबद्धेयं न विपद्येते कर्हिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्तो परराम तन्महद्भूतं नभो लिङ्गमलिङ्गमीश्वरम् अहं च तस्मै महतां महीयसे शीर्षनाभनामं विदधेनुकम्पितः नामान्यनन्तैषः तत्कृपः पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गां पर्यटनस्तुष्टमनः गतस्पृहा कालं प्रतीक्षन् विमदो विमत्सरः एवं कृष्णमतेर्ब्रह्मन् न शक्तश्यामलात्मनः कालः प्रादुरभूत्काले तडित्सौदामनी यथा प्रयोज्यमाने मयि तां शुद्धां भागवतीं तनुम् आरब्धकर्मनिर्वाणो न्यपतत्पाञ्चभौतिकः कल्पान्त इदमादाय शयानेऽम्भश्रुदन्वतः शिशैशोरणुप्राणं विविशेऽन्तरहं विभोः सहस्रयुगपर्यन्ते उत्थायेदं शुश्रूषतः मरीचिमिश्रा ऋषयः प्राणेभ्योऽहं च जज्ञिरे अन्तर्बहिश्च लोकास्त्रीन् पर्यम्यस्कन्दतव्रतः अनुग्रहान् महाविष्णोरविघातगतिः क्वचित् देवदत्तामिमां वीणां स्वरब्रह्मविभूषितां मूर्छयित्वा हरिकथां गायमानश्चराम्यहम् प्रगायतः स्ववीर्याणि तीर्थपादः प्रियस्रवः आहूत एव मे शीघ्रं दर्शनं याति चेतसि एतद्ध्यातुरचित्तानां मात्रास्पर्शेच्छया मुहुः भवशन्दुप्लवो दृष्टो हरिचर्यानुवर्णनम् यमादिभिर्योगपथैः कामलोभहतो मुहुः मुकुन्दसेवया यद्वत् तथात्माध्यानसंयति सर्वं तदिदमाख्यातं यत्पृष्टोऽहं त्वया नघ जन्मकर्मरहस्यं मे भवतश्चात्मतोषणं सूत उवाच एवं सम्भाष्य भगवान् नारदो वासवीश्रुतम् आवन्त्र्य वीणां रणयन् ययौ यादृक्षको मुनिः अहो देवर्षिधन्योऽयं यत्कीर्तिं सार्गधन्वनः गायन्वाद्यन्यदं तन्त्र्या रमयत्यातुरं जगत् जय जय श्रीमद्भागवते महापुराणे पारमहंसां संहितायां प्रथमस्कन्धे व्यासनारदसंवादे षष्ठोत्सवः श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जय श्री कृष्ण।